श्री श्रीदुर्गे त्रिजगन्मातः श्रीमत्कामेशभाविनी उत्तिष्ठगिरिजादेवी कर्तव्यम् लोकरक्षणम् महाकाली महालक्ष्मी श्रीसरस्वतीरूपिणी उत्तिष्ठ कुरु सुप्रभातम् देवेशि उत्तिष्ठोत्तिष्ठदेवे शिवकामिनी मातः कनकदुर्गाम्बा त्रैलोच्यम् मङ्गलम् कुरु शनैरुन्मील्य हे मातः पद्मायत च सुलोचने सुप्रभातमनुगृह्या भक्तान् पालय सर्वदा दुर्गे कनकदुर्गाम्ब कदम्बवनचारिणि सदा शिवाङ्कशयने उत्तिष्ठकमलेक्षणे सदा शिवाङ्कशयने उत्तिष्ठकमलेक्षणे योगक्षेमाय जगताम् उत्तिष्ठ जगदम्बिके दुर्गे कनकदुर्गाम्ब सुप्रभातम् वितन्यताम् करुणारुणनेत्रान्तकमनीयदृशा तवा सुप्रभातम् भवेद्दुर्गे जगत्कल्याणकारिणी त्वत्सेवनसमासक्तचित्ताः देवाङ्गनायिवाः चिन्तामणिगृहे चेम्बाः द्वारि तिष्ठन्ति पश्यताः मङ्गलम् तूर्यनादैस्ते निवेदयितुमिच्छति दुर्गे कनकदुर्गाम्बा पश्य तद्भक्तमण्डलम् वात्सल्यपूर्णनेत्रान्त सुधासेचन दृष्टिभिः सुप्रभातम् कुरुष्वाद्या दुर्गे दुर्गतिहारिणी कामेश्वराङ्कशयनादृतभद्रमूर्ते अत्यर्थदेह परिभूषित सुन्दराङ्गी त्वद्दर्शनार्थनिह देवगणाः प्रवृत्ताः दुर्गाम्ब देवि वरदे कुरु सुप्रभातम् शारीरसौख्यमिह यच्छति वा तपोतो नासापुटम् नयति पुष्पसुगन्धमारात् आकाशमेघपटले रुणकान्तिरेखा दुर्गाम् भजे वरदे पुरु सुप्रभातम् त्वत्केशपाशघनकान्ति पराजितास्ते धावन्ति पश्य तमसाम् पटलाः सुदूवम् दिक्कालिनीवदनकान्तिरहो विवर्णा दुर्गाम्बदेवि वरदे पुरु सुप्रभातम् कासारवारजलपुरमहोदरेषु वीरास्त्वदीयनयनाञ्चलसौभगस्य सन्दर्शनोत्सुकतया च समुत्पतन्ति दुर्गान्व देवि वरदे पुरुषुप्रभातुम् मन्दप्रसन्नगमनम् तव दृष्ट्वा मराळलनाख शीघ्रम् दिशन्तु विचलन्तु जलाशयेषु दुर्गाम् वि वरदे पुरुषुप्रभातम् आकर्णमायत मनोहरनेत्रयुग्मम् पश्यन्ति चेत्तव मृगा विचलन्ति शीघ्रम् आपूर्यलोककतिमायतनेत्रकान्त्या दुर्गाम् वि वरदे पुरुषप्रभातम् रेखात्रयाकलित सुन्दर कण्ठदेशे सम्पूरिता मधुरनादमरन्द धारा वेदाखिलप्रसृतमन्त्र विराजमाना दुर्गाम्ब देवि वरदे पुरुषप्रभातम् सिंहासनेश्वरि श्रितार्तिहरे महेशि चिन्तामणि गृहनिवासिनि चित्स्वरूपे शुभ्रूलताविजितमन्मथहस्तचापे दुर्गाम्बदे वरदे पुरसुप्रभातम् लीलानुकल्पितमनोहरकर्म पद्मे दोनाय मानवरकुन्तलशोभितास्ये बाले रुणारुण विशेषकमङ्गे भजे विवरदे पुरु सुप्रभातम् कृष्णानदीतटविभासि तदिव्यदेशे इन्द्राद्रिशृङ्गतलभासुरमन्दिरे ते उद्धर्तुमिच्छसि जनान् जननीयतोऽसि दुर्गाम्बदे वरदे पुरु सुप्रभातम् अम्ब त्वदीयपदपङ्कजसेवनार्थम् आशेतुशीतनगभक्तजनाः समेत्या पूजादि सर्वविधसेवन दत्तचित्ताः दुर्गाम्ब श्रीमल्लिकार्जुन विभोः त्वम् सर्वेक्षितार्थफलदायिनि सन्निविष्टा दुर्गाम्बदेवि वरदे पुरुषप्रभातम् तत्कैकभासुरनिषूदिनि शल्यहन्त्री व्याघ्राजिनाम्बरधरे कलिदोषदूरे स्वर्गाधिपे समरमर्जितदैत्यसङ्घे दुर्गाम्बजे वरदे कुरु सुप्रभातम् चामण्डि चण्डि युधिदण्डितचण्डमुण्डे चण्डप्रचण्ड परमर्दनपण्डितेऽम्बा भण्डार्यने करिपुसङ्घविनाशकर्त्री दुर्गाम्ब देवि वरदे कुरु सुप्रभातम् आश्वीयमाशिषिकपक्षलवाह्निकेऽम्बा दीक्षाविधिक्रमपरैः परमप्रपत्त्या सम्पूजिता भवसि लोकहितार्थमेव दुर्गाम्बदेवि वरदे पुरसुप्रभातम् श्रीराघवोऽपि दशकन्धरमर्दनाय पूजाम् विधाय तव तत्र विजित्य शत्रुन् लङ्कापुराजनगजाम् पुनरानिनाय दुर्गाम् वदेवि वरदे पुरुसुप्रभातम् प्रालम्बितौस्तुभमणिस्तनमण्डलेम् वा श्रीमेखलामणिविभाषि कटिप्रदेशे आदाङ्गुळीजितदिवाकरकान्तिपुञ्जे दुर्गाम् वदेवि वरदे पुरुसुप्रभातम् राजेन्द्रकोटिमकुटीमनिरञ्जितान्ध्रे कन्दर्प दर्पहर सुन्दर दिव्यकान्ते माणिक्यकान्तिपरिभावि सुदन्तपङ्क्ते दुर्गाम्बदेवि वरदे पुरु सुप्रभातम् बालेन्दुशेखर विभूति वपुर्विभक्ते पीठ विराजमाने सुष्ठिस्थितिप्रलय केलुषु संस्थिता त्वम् दुर्गाम्बदेवि वरदे कुरु सुप्रभातम् आब्रह्मकीटजननि त्रिपुरेशजाये धूम्राक्षमर्दिनि शिवे परदेवताम्बा श्रीराजराजपरमेश्वरि चित्स्वरूपी दुर्गाम्बदेवि वरदे कुरु सुप्रभातम् केयूरहारमणि कङ्कणकुण्डलाढ्ये पाशाङ्कुशाशिहरिचक्रशुचापहस्ते श्रीपद्मनाभगिनि श्रितभक्तपाले दुर्गाम्ब वरदे कुरु सुप्रभातम् दिव्याम्बरे दिविजयोदसेव्यमाने पूर्णेन्दुबिम्बवदने करुणान्तरङ्गे सङ्गीतकाव्यरसिके पृदुकम् बुकण्ठे दुर्गाम्बदेवि वरदे कुरु सुप्रभातम् भक्तिप्रिये भुजगभूषण सेव्यमाने नामप्रिये मदनजीवनसम्प्रदात्रि सौभद्रिके सुजनवन्दितपादपद्मे दुर्गाम्बदेवि वरदे पुरुषुप्रभातम् दक्षप्रजापतिसुते भवरोगवैद्ये मत्ते भवत्र जननि प्रमादार्चिताम्ब ताम्बूलपूरितसुचिस्मितसोऽभिवक्त्रे दुर्गाम्ब देवि वरदे पुरुषुप्रभातम् बिम्बाधरोपरि रसत्सुकतुन्दनाशे टङ्कदीधिति मनोहरगण्डयुग्मे तारुण्यपूर्णकमनीयमुखाम्बुजाते दुर्गाम्ब देवि वरदे पुरु सुप्रभातम् विन्ध्याद्रिवासिनि शुभङ्करि धर्मनिष्ठे श्रीचक्रराजनिलये शिवदूतिकान्ते निम्बप्रिये निगमशाखि दुर्गाम्बदेवि वरदे कुरु सुप्रभातम् श्रीनारदादिमुनिसत्तमव चन्द्रार्कवह्निनयने प्रजताद्रिवासे विश्वे सचित्तकुमुदप्रियचन्द्रिकाम्बा दुर्गाम्बदेवि वरदे कुरु सुप्रभातम् श्रीपारिजातकुसुमाञ्चितनीलवेणी माध्वी सुधा मधुरमञ्जुलकीरवाणी बालेञ्जुमौलि परिरम्भणलोलपाणि दुर्गाम्ब देवि कुरु सुप्रभातम् लाक्षारसारुण सुकोमल दिव्यपादे प्रसाधित विशेष कफालभागे गन्धर्वयक्षवनिता जन दीयमाने दुर्गाम्ब देवि वरदे पुरसप्रभातम् दिव्यदेशे दिव्य देशे इन्द्राग्रिशृङ्गतलभासुरमन्दिरे ते उद्धक्तुमिच्छसि जनान् जननी यतोऽसि दुर्गाम्ब देवि वरदे पुरसप्रभातम् नमस्ते नमस्ते महादेवी दुर्गे नमस्ते समस्तान्तरङ्गाधिवासे नमस्ते नमस्ते महादेवयाये सदा रक्षमाम् देवी दुर्गा भवानी नमस्ते नमस्ते महादेवी दुर्गे नमस्ते समस्तान्तरङ्गाधिवासे नमस्ते नमस्ते महादेव जाये सदा रक्ष माम् देवी चन्द्रशेखर श्रीवत्सतोत्र श्री, श्री दुर्गा सुप्रभाताख्यम् रचितम् लोकशान्तये सुप्रभातमिजम् पुण्यम् यः पठेद्भक्तिमान् नरः अम्बा करुणया तस्याः कार्यसिद्धिर्भवेत् सदा